वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य माघ शुक्ल नवम्याः सोमवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य जनवरी त्रिंशत्तम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् वार्ता संपादकः सामल मोहनः, वार्ता प्रवाचकः अम्बालं पार्थसारथिः। अद्यतन वार्ताः। दक्षिणाफ्रीका देशे संचालितानां अंडर 19 T20 महिला क्रिकेट क्रीडास्पर्धानां फाइनल्स मध्ये ह्यः भारतस्य गणः इंग्लैंड गणेन सह क्रीडित्वा जितवान् आसीत्। अस्मिन् अवसरे BCCI कार्यदर्शी जैशा महोदयः ह्यः क्रीडाकारेभ्यः पंचकोटि रूप्यकाणां साहाय्य निधिं प्रकटितवान्। भारतस्य विदेशांग मंत्री जयशंकर महोदयः ह्यः स्वेन लिखितस्य दि इंडिया वे स्ट्रैटेजीज फॉर अनसर्टेन वर्ल्ड इत्येतस्य पुस्तकस्य आविष्करणोत्सवे भाषणं कुर्वन् राजदूत कार्येषु आंजनेयः कृष्णः च प्रपंचे एव महान्तौ राजदूतौ आस्ताम् इत्येवं सूचितवान्। केन्द्र सर्वकारः भारतस्य स्वतंत्रतायाः अमृतमहोत्सवानाम् अवसरे देहल्याः राष्ट्रपति भवने विद्यमानस्य मुघल उद्यानस्य नाम ह्यः अमृत उद्यान इव परिवर्तितवान्। सनातन धर्मः एव अस्माकं राष्ट्रीय धर्मः वर्तते। अस्माकं देशः सुरक्षितः भवेत्। अस्माकं देशः प्रपंचे एव उत्तमनाम संपादयेत्। अस्माकं हिंदू धर्म प्रदेशान् अपवित्रं कुर्वन्ति चेत् तेषां निवारणाय प्रचारः करणीयः इत्येवं उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथ महोदयः ह्यः सूचितवान्। प्रधानमंत्री ग्रामीण सड़क योजनायाः द्वारा आंध्र प्रदेशस्य ग्रामीण प्रदेशेभ्यः नगराणि प्रति राष्ट्रीय मार्गान् प्रति च नूतन मार्गान् निर्मातुं केन्द्र सर्वकारः राज्य सर्वकारः च विचिन्तयतः इति। तेलंगाणायाः भाग्यनगरस्य शिवानन्दाश्रमे पूज्यश्री स्थितप्रज्ञानन्द सरस्वती स्वामिनः अध्यक्षत्वेन संचालिते एकस्मिन् कार्यक्रमे स्वामी तत्त्वविदानन्द सरस्वती महोदयः ह्यः गीता विजन यूट्यूब वाहिनीम् आविष्कृतवान्। तथैव अस्मिन् कार्यक्रमे भूतपूर्व DGP डॉक्टर अरविंदराव महोदयः मुख्य अतिथिरूपेण भागं गृहीत्वा गीता विजन जालपुटम् आविष्कृत्य भाषणं कुर्वन् तेलुगु राज्ययोः एषः विनूतन प्रयोगः वर्तते। एतेन युवानः भगवद्गीता विषये अनुप्रेरिताः भविष्यन्ति इत्येवं सूचितवान्। इति वार्ताः। अद्यतनं सुभाषितम्। यथा नद्यस्यन्दमानाः समुद्रे अस्तं गच्छन्ति नामरूपे विहाय तथा विद्वान् नामरूपाद्विमुक्तः परात्परं पुरुषमुपैति दिव्यम्। भावः। यथा नद्यः सरित्वा सरित्वा अन्ते समुद्रे मिलित्वा नामरूपान् विसर्जयन्ति तथा एव विद्वांसः नामरूपविमुक्तः भूत्वा परात्पर दिव्यब्रह्मणि एव लीनाः भवन्ति इति।